स्वसमेदुते विश्वदः सोमरश्नेयं भवावाजस्य संगते श्रीशनैश्चरमहास्वामिने नमः। क्षीरेण स्नापयामि। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदाशिवो। ईशानमन्त्रेण शुद्धोदकेन स्नापयामि। दधिग्रामण्णाकारेशं ज्येष्ठा ह्रस्वस्य वाजनः सुरभिनो मुखाकरत्प्रणा आयुषं दिगारिशतो श्री शनैश्चरस्वामिने नमः। ॐ इति दद्ना स्नापयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। शुद्धोदकेन स्नापयामि। शुक्रमसरज्योतिरसि तेजोऽसि देवो वस्य वितोत्पुनः तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः श्रीशनैश्चरस्वामिने नमः। घृतेन स्नापयामि। अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः